श्री गणेशाय नमः। श्री हनुमते नमः। श्री मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो राम कृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हरते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो राम कृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्त्रे मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्त्रे मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो राम कृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्ते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो राम कृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्ते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिन्नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिन्नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रदनमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रदनमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्ते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिन्नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिन्नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र। मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्त्रे मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिं नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिं नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्त्रे मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा। गत्वा मारुतिं स्वगुरुं तथा। श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिन्नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिन्नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रदनमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रदनमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्ते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिन्नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिन्नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रदनमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रदनमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हर्ते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो राम रहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः। ससीतं राघवं नत्वा मारुतिं स्वगुरुं तथा श्रीमारुतिप्रसादाय पूर्वे श्रीमारुतिस्तवम्। नमस्ते रामदूताय रामभक्ताय ते नमः। श्रीहनुमन्नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते वायुपुत्राय अञ्जनासूनवे नमः। कपीन्द्राय नमस्तुभ्यं मारुते ते नमो नमः। गदाधारिन्नमस्तुभ्यं मद्रिधारक ते नमः। विघ्नहारिन्नमस्तेस्तु मारुते ते नमो नमः। नमः सुखप्रदात्रे ते दुःखहारक ते नमः। नमो रामकृपापात्र मारुते ते नमो नमः। ज्ञानप्रद नमस्तुभ्यं भक्तिदायक ते नमः। भक्तिप्रद नमस्तुभ्यं मारुते ते नमो नमः। नमो लङ्घितपाथोधे लङ्कादाहक ते नमः। नमः सीतासुचो हरते मारुते ते नमो नमः। नमो राक्षससंहन्त्रे भक्तानां रक्षिणे नमः। नमस्तारकदात्रे च मारुते ते नमो नमः। नमो रामरहस्यज्ञ वेदान्तवेदिने नमः। नमो दयानिधानाय मारुते ते नमो नमः। नमो बलसमुद्राय मनोवेगाय ते नमः। महावीर नमस्तुभ्यं मारुते ते नमो नमः। नमस्ते मैथिली शिष्य ब्राह्मणो गुरवे नमः। नमः श्रीरामदासाय मारुते ते नमो नमः। आचार्य वासवा श्रीमद् राघवानन्द निर्मितः मारुतेर्हि प्रसादाय भगवतान् मारुतिस्तवः।